श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीशनैश्वराय नमः। अथ शनिवज्रपञ्जरकवचम् ध्यानम्। नीलाम्बरो नीलवपुः किरीटी ग्रद्धस्थिता शस्त्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिमदमुत्तमम्। कवचं देवतावासं वज्रपञ्जरसङ्कटं शनैश्वरप्रीतिकरं सर्वसौभाग्यदायकम्। अथ श्रीशनिवज्रपञ्जरकवचम्। ॐ श्रीशनैश्वरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिस्यैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वशितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरूममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थो सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिवज्रपञ्जरकवचं सम्पूर्णम्। ध्यानम्। नीलाम्बरो नीलवपुः किरीटी ग्रद्धस्थिता शस्त्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः।
ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिमदमुत्तमम् कवचं देवतावासं वज्रपञ्जरसङ्कटं शनैश्वरप्रीतिकरं सर्वसौभाग्यदायकम् अथ श्रीशनिवज्रपञ्जरकवचम् ॐ श्रीशनैश्वरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिस्यैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वशितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरूममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थो सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिवज्रपञ्जरकवचं सम्पूर्णम्। ध्यानम् नीलाम्बरो नीलवपुः किरीटी ग्रद्धस्थिताशस्त्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिमदमुत्तमम् कवचं देवतावासं वज्रपञ्जरसङ्कटं शनैश्वरप्रीतिकरं सर्वसौभाग्यदायकम् अथ श्रीशनिवज्रपञ्जरकवचम् ॐ श्रीशनैश्वरः पातु
भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिस्सेव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वशितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरूममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थो सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिवज्रपञ्जरकवचं सम्पूर्णम्। ध्यानम् नीलाम्बरो नीलवपुः किरीटी ग्रद्धस्थिता शस्त्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिमदमुत्तमम् कवचं देवतावासं वज्रपञ्जरसङ्कटं शनैश्वरप्रीतिकरं सर्वसौभाग्यदायकम्। अथ श्रीशनिवज्रपञ्जरकवचम्। ॐ श्रीशनैश्वरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिस्सेव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता
कुक्षिं पात्वशितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरूममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थो सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिवज्रपञ्जरकवचं सम्पूर्णम्। ध्यानम् नीलाम्बरो नीलवपुः किरीटी ग्रद्धस्थिता शस्त्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिमदमुत्तमम् कवचं देवतावासं वज्रपञ्जरसङ्कटं शनैश्वरप्रीतिकरं सर्वसौभाग्यदायकम्। अथ श्रीशनिवज्रपञ्जरकवचम्। ॐ श्रीशनैश्वरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिस्सेव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वशितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरूममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं
पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थो सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिवज्रपञ्जरकवचं सम्पूर्णम्। ध्यानम् नीलाम्बरो नीलवपुः किरीटी ग्रद्धस्थिता शस्त्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिमदमुत्तमम् कवचं देवतावासं वज्रपञ्जरसङ्कटं शनैश्वरप्रीतिकरं सर्वसौभाग्यदायकम्। अथ श्रीशनिवज्रपञ्जरकवचम्। ॐ श्रीशनैश्वरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिस्यैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वशितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरूममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थो सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्
इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिवज्रपञ्जरकवचं सम्पूर्णम्। ध्यानम् नीलाम्बरो नीलवपुः किरीटी ग्रद्धस्थिता शस्त्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिमदमुत्तमम्। कवचं देवतावासं वज्रपञ्जरसङ्कटं शनैश्वरप्रीतिकरं सर्वसौभाग्यदायकम्। अथ श्रीशनिवज्रपञ्जरकवचम्। ॐ श्रीशनैश्वरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिस्यैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वशितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरूममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थो सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिवज्रपञ्जरकवचं सम्पूर्णम्। ध्यानम्
नीलाम्बरो नीलवपुः किरीटी ग्रद्धस्थिताशस्त्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिमदमुत्तमम्। कवचं देवतावासं वज्रपञ्जरसङ्कटं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। अथ श्रीशनिवज्रपञ्जरकवचम्। ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिस्यैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वशितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरूममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थो सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिवज्रपञ्जरकवचं सम्पूर्णम्।